ଜୟ କୁବେର ବନ୍ଧୁମାନେ, ଆଜି ଏଇ ଭିଡ଼ିଓରେ ମୁଁ ଆପଣମାନଙ୍କ ସହିତ ଏହି କୁବେର ଦେବଙ୍କ ମହାଶକ୍ତିଶାଳୀ ମନ୍ତ୍ର ସେୟାର କରିବାକୁ ଯାଉଛି। ଆପଣ ଶୁଣିବା ମାତ୍ରକେ ସମସ୍ତ ପଇସା ସମ୍ବନ୍ଧ ପ୍ରୋବ୍ଲେମ୍ ସମସ୍ତ ସମାଧାନ ହେବାକୁ ଲାଗିବ। ବ୍ୟବସାୟ ବାଣିଜ୍ୟ ଲାଭ ପାଇଁ ହେଉ କିମ୍ବା ଚାକିରି କ୍ଷେତ୍ରରେ ଉନ୍ନତି, କିମ୍ବା ଚାକିରି ଚାହୁଁଥିଲେ ଚାକିରି ମିଳିବ। ଋଣ କରଜରେ ବୁଡ଼ିଥିଲେ ସେଥିରୁ ଉଦ୍ଧାର ପାଇଁ ହେଉ, ଆପଣଙ୍କର ଧନ ଟଙ୍କା ସମ୍ପତ୍ତି ସବୁ ସମସ୍ୟାର ସମାଧାନ ହେବ। ଏହି ମନ୍ତ୍ରକୁ ଶୁଣିବା ମାତ୍ରକେ ଦେଖିବେ ଆପଣଙ୍କର ଜୀବନରେ କେମିତି ଉଦ୍ଧାର ଆସିବ। ଦିନକୁ ଦିନ ଆପଣଙ୍କର ବହୁତ ଲାଭ ହେବ। କିନ୍ତୁ ଆପଣମାନେ ମନରେ ବହୁତ ଗଭୀର ବିଶ୍ୱାସ ଏବଂ ମନରେ ଭକ୍ତିର ସହିତ ଶୁଣିବା ଦରକାର। ଏହି ମନ୍ତ୍ରକୁ ପ୍ରତ୍ୟେକ ଦିନ ଶୁଣିଲେ ଆପଣମାନଙ୍କୁ କୁବେର ଦେବଙ୍କର କୃପା ମିଳିବ। କୃପା ମିଳିବା ସଙ୍ଗେ ସଙ୍ଗେ ବହୁତ ଧନ ସମ୍ପତ୍ତି ପରିପୂର୍ଣ୍ଣ ହୋଇଥାଏ। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟ ଧିପତୟେ ଧନଧାନ୍ୟ ସମୃଦ୍ଧିଂ ମେ ଦେହି ଦାପୟ ସ୍ୱାହା। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟ ଧିପତୟେ ଧନଧାନ୍ୟ ସମୃଦ୍ଧିଂ ମେ ଦେହି ଦାପୟ ସ୍ୱାହା। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟାଧିପତୟେ ଧନଧାନ୍ୟ ସମୃଦ୍ଧିଂ ମେ ଦେହି ଦାପୟ ସ୍ୱାହା। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟାଧିପତୟେ ଧନଧାନ୍ୟ ସମୃଦ୍ଧିଂ ମେ ଦେହି ଦାପୟ ସ୍ୱାହା। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟାଧିପତୟେ ଧନଧାନ୍ୟ ସମୃଦ୍ଧିଂ ମେ ଦେହି ଦାପୟ ସ୍ୱାହା। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟାଧିପତୟେ ଧନଧାନ୍ୟ ସମୃଦ୍ଧିଂ ମେ ଦେହି ଦାପୟ ସ୍ୱାହା। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟାଧିପତୟେ ଧନଧାନ୍ୟାଧି ସମୃଦ୍ଧିଂ ମେ ଦେହି ଦାପୟ ସ୍ୱାହା। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟାଧିପତୟେ ଧନଧାନ୍ୟ ସମୃଦ୍ଧିଂ ମେ ଦେହି ଦାପୟ ସ୍ୱାହା। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟାଧିପତୟେ ଧନଧାନ୍ୟ ସମୃଦ୍ଧିଂ ମେ ଦେହି ଦାପୟ ସ୍ୱାହା। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟାଧିପତୟେ ଧନଧାନ୍ୟ ସମୃଦ୍ଧିଂ ମେ ଦେହି ଦାପୟ ସ୍ୱାହା। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟାଧିପତୟେ ଧନଧାନ୍ୟ ସମୃଦ୍ଧିଂ ମେ ଦେହି ଦାପୟ ସ୍ୱାହା। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟାଧିପତୟେ ଧନଧାନ୍ୟ ସମୃଦ୍ଧିଂ ମେ ଦେହି ଦାପୟ ସ୍ୱାହା। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟାଧିପତୟେ ଧନଧାନ୍ୟ ସମୃଦ୍ଧିଂ ମେ ଦେହି ଦାପୟ ସ୍ୱାହା। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟାଧିପତୟେ ଧନଧାନ୍ୟାଦି ସମୃଦ୍ଧିଂ ମେ ଦେହି ଦାପୟ ସ୍ୱାହା। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟାଧିପତୟେ ଧନଧାନ୍ୟ ସମୃଦ୍ଧିଂ ମେ ଦେହି ଦାପୟ ସ୍ୱାହା। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟାଧିପତୟେ ଧନଧାନ୍ୟ ସମୃଦ୍ଧିଂ ମେ ଦେହି ଦାପୟ ସ୍ୱାହା। ଓମ୍ ୟକ୍ଷାୟ କୁବେରାୟ ବୈଶ୍ରବଣାୟ ଧନଧାନ୍ୟାଧିପତୟେ। धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यादिसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतेः धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपते धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपते धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपते धनधान्याधि समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपते धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपते धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपते धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपते धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपते धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपते धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपते धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्य समृद्धि मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि दापय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यसमृद्धिं मे देहि तपय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धन्यध्यानाधिपतेः धन्यध्यानसमृद्धिं मे देहि तपय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धन्यध्यानाधिपतेः धन्यध्यानसमृद्धिं मे देहि तपय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धन्यध्यानाधिपतेः धन्यध्यानसमृद्धिं मे देहि तपय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धन्यध्यानाधिपतेः धन्यध्यानसमृद्धिं मे देहि तपय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धन्यध्यानाधिपतेः धन्यध्यानसमृद्धिं मे देहि तपय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धन्यध्यानाधिपतेः धन्यध्यानसमृद्धि मे देहि तपय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धन्यध्यानाधिपतेः धन्यध्यानसमृद्धिं मे देहि तपय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धन्यध्यानाधिपतेः धन्यध्यानसमृद्धिं मे देहि तपय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धन्यध्यानाधिपतेः धन्यध्यानसमृद्धिं मे देहि तपय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धन्यध्यानाधिपतेः धन्यध्यानसमृद्धिं मे देहि तपय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धन्यध्यानाधिपतेः धन्यध्यानसमृद्धिं मे देहि तपय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धन्यध्यानाधिपतेः धन्यध्यानसमृद्धिं मे देहि तपय स्वाहा। ॐ यक्षाय कुबेराय वैश्रवणाय धन्यध्यानाधिपतेः धन्यध्यानसमृद्धिं मे देहि तपय स्वाहा।